चतुर्थोऽध्यायः प्रथमः खण्डः वायुप्राणयोर्ब्रह्मणः पाददृष्ट्यध्यासः पुरस्ताद्वर्णितः। अथेदानीं तयोः साक्षाद्ब्रह्मत्वेनोपास्यत्वायोत्तरमारभ्यते। सुखावबोधार्थ आख्यायिका विद्यादानग्रहणविधिप्रदर्शनार्थ च श्रद्धान्नदानानुद्धतत्वादीनां च विद्याप्राप्तिसाधनत्वं प्रदर्श्यते। आख्यायिकया जानश्रुतिर्ह पौत्रायणः श्रद्धादेयो बहुदायी बहुपाक्य आस स ह सर्वत आवसथान्मापयाञ्चक्रे सर्वत एव मेन्नमत्स्यन्तीति। जानश्रुतिः जनश्रुतस्यापत्यं ह इति ह्यर्थः। पुत्रस्य पौत्रः पौत्रायणः स एव श्रद्धादेयः श्रद्धापुरःसरमेव ब्राह्मणादिभ्यो यमस्येति श्रद्धादेयः। बहुदायी प्रभूतं दातुं शीलमस्येति बहुदायी। बहुपाक्यः बहुपक्तव्यमहन्यहनि गृहे यस्यासौ बहुपाक्यः। भोजनार्थिभ्यो बह्वस्य गृहेन्नं पच्यत इत्यर्थः। एवं गुणसम्पन्नोऽसौ जानश्रुतिः पौत्रायणो विशिष्टे देशे काले च कस्मिंश्चिदास बभूव। सः सर्वतः सर्वासु दिक्षु ग्रामेषु नगरेषु आवसथानेत्य वसन्ति येष्विति आवसथाः तान् मापयाञ्चक्रे कारितवानित्यर्थः। सर्वत एव मे मम अन्नं तेष्वावसथेषु वसन्तः अत्स्यन्ति भोक्ष्यन्त इत्येवमभिप्रायः। अथ ह सा निशायामतिपेतुस्तद्धैव ह सोह समभ्युवाद हो होयि भल्लाक्ष भल्लाक्ष जानश्रुतेः पौत्रायणस्य समं दिवा ज्योतिराततं तन्मा प्रसाङ्क्षीस्तत्त्वा मा प्रधाक्षीरिति। तत्रैवं सति राजनि तस्मिन् धर्मकाले हर्म्यतलस्थे अथ ह हंसा निशायां रात्रौ अतिपेतुः। ऋषयो देवता वा राज्ञोन्नदानगुणैस्तोषिताः सन्तः हंसरूपा भूत्वा राज्ञो दर्शनगोचरे अतिपेतुः पतितवन्तः। तस्मिन् काले तेषां पततां हंसानाम् एकः पृष्ठतः पतन् अग्रतः पतन्तं हंसमभ्युवाद अभ्युक्तवान् हो होयीति भो भो इति सम्बोध्य भल्लाक्ष भल्लाक्षेत्यादरं दर्शयन् यथा पश्याश्चर्यमिति तद्वत् भल्लाक्षेति मन्ददृष्टित्वं सूचयन्नाह। अथवा सम्यग् ब्रह्मदर्शनाभिमानवत्वात् तस्य असकृदुपालब्धस्तेन पीड्यमानोमर्षितया तत्सूचयति भल्लाक्षेति। जानश्रुतेः पौत्रायणस्य समं तुल्यं दिवा द्युलोकेन ज्योतिः प्रभास्वरम् अन्नदानादिजनितप्रभावजम् आततं व्याप्तं द्युलोकस्पृगित्यर्थः। दिवा अह्ना वा समं ज्योतिरित्येतत्। तन्मा प्रसाङ्क्षीः सञ्जनं सक्तिं तेन ज्योतिषा सम्बन्धं मा कार्षिरित्यर्थः। तत्प्रसञ्जनेन तत् ज्योतिः त्वां मा प्रधाक्षीः मा दहत्वित्यर्थः। पुरुषव्यत्ययेन मा प्रधाक्षीदिति। तमुः परः प्रत्युवाच कंवर येन मे तत्सन्त सयुग्वानमिव रायिक्वमात्थेति यो नु कथ सयुग्वा रायिक्व इति।
तम् एवमुक्तवन्तं परः इतरोऽग्रगामी प्रत्युवाच अरे निकृष्टोऽयं राजा वराकः। तं कमु येनं सन्तं केन माहात्म्येन युक्तं सन्तमिति कुत्सयति येनमेवं सबहुमानमेतद्वचनमात्थरायिक्वमिव सयुग्वानम्। सः युग्वना गन्त्र्या वर्तत इति सयुग्वा रायिक्वः। तमिव आत्थ एनम् अननुरूपमस्मिन्नयुक्तमीदृशं वक्तुं रायिक्वा इवेत्यभिप्रायः। इतरश्च आह यो नु कथं त्वयोच्यते सयुग्वा रायिक्वः। इत्युक्तवन्तं भल्लाक्ष आह शृणु यथा स रायिक्वः। यथा कृताय विजितायाधरेयाः सम्यन्त्येवमेनं सर्वं तदभिसमैति यत्किञ्च प्रजाः साधु कुर्वन्ति यस्तद्वेद यत् स वेद स मयैतदुक्त इति। यथा लोके कृतायः कृतो नामायो द्यूतसमये प्रसिद्धश्चतुर्ङ्कः स यदा जयति द्यूते प्रवृत्तानाम् तस्मै विजिताय तदर्थमितरे त्रिद्व्येकाङ्का अधरेयाः त्रेताद्वापरकलिनामानः सम्यन्ति सङ्गच्छन्तेऽन्तर्भवन्ति। चतुर्ङ्के कृताये त्रिद्व्येकाङ्कानां विद्यमानत्वात्तदन्तर्भवन्तीत्यर्थः। यथा अयं दृष्टान्तः एवमेनं रायिक्वं कृतायस्थानीयं त्रेताद्ययस्थानीयं सर्वं तदभिसमैति अन्तर्भवति रायिक्वे। किं तत् यत्किञ्च लोके सर्वाः प्रजाः साधु शोभनं धर्मजातं कुर्वन्ति तत्सर्वं रायिक्वस्य धर्मेऽन्तर्भवति। तस्य च फले सर्वप्राणिधर्मफलमन्तर्भवतीत्यर्थः। तथा अन्योऽपि कश्चित् यः तत् वेद्यं वेद। किं तत् यत् वेद्यं सः रायिक्वः वेद। तद्वेद्यमन्योऽपि यो वेद तमपि सर्वप्राणिधर्मजातं तत्फलं च रायिक्वमिवाभिसमैतीत्यनुवर्तते। सः एवं भूतः अरायिक्वोऽपि मया विद्वान् एतदुक्तः एवमुक्तः। रायिक्ववत्स एव कृतायस्थानीयो भवतीत्यभिप्रायः। तदुह जानश्रुतिः पौत्रायण उपशुश्राव सः सञ्जिहान एव क्षत्तारमुवाचाङ्गारे ह सयुग्वानमिव रायिक्वमात्थेति यो नु कथं सयुग्वा रायिक्व इति। यथा कृताय विजितायाधरेयाः सम्यन्त्येवमेनं सर्वं तदभिसमैति यत्किञ्च प्रजाः साधु कुर्वन्ति यस्तद्वेद यत् स वेद स मयैतदुक्त इति। तदुह तदेतदीदृशं हंसवाक्यमात्मनः कुत्सारूपमन्यस्य विदुषो रायिक्वादेः प्रशंसारूपमुपशुश्राव श्रुतवान् हर्म्यतलस्थो राजा जानश्रुतिः पौत्रायणः। तच्च हंसवाक्यं स्मरन्नेव पौनःपुन्येन रात्रिशेषमतिवाहयामास। ततः स वन्दिभिः राजा स्तुतियुक्ताभिर्वाग्भिः प्रतिबोध्यमानः उवाच क्षत्तारं सञ्जिहान एव शयनं निद्रां वा परित्यजन्नेव। हेङ्गवत्स अरे सयुग्वानमिव रायिक्वमात्थ किं माम्। स एव स्तुत्यर्हो नाहमित्यभिप्रायः। अथवा सयुग्वानं रायिक्वमात्थ गत्वा मम तद्दिदृक्षाम्। तदा इव शब्दोऽवधारणार्थोऽनर्थको वा वाच्यः।
स च क्षत्ता प्रत्युवाच रायिक्वानयनकामो राज्ञोऽभिप्रायज्ञः यो नु कथं सयुग्वा रायिक्वा इति। राज्ञा एवं चोक्तः आनेतुं तच्चिह्नं ज्ञातुमिच्छन् यो नु कथं सयुग्वा रायिक्वा इत्यवोचत्। स च भल्लाक्षवचनमेवावोचत् तस्य स्मरन्। स हा क्षत्तान्विष्य नाविदमिति प्रत्ययाय त होवाच यत्रारे ब्राह्मणस्यान्वेषणा तदेनमर्चेति। स हा क्षत्ता नगरं ग्रामं वा गत्वा अन्विष्य रायिक्वं नाविदं न व्यज्ञासिषमिति प्रत्ययाय प्रत्यागतवान्। तं होवाच क्षत्तारम् अरे यत्र ब्राह्मणस्य ब्रह्मविदा एकान्तेरण्ये नदीपुलिनादौ विविक्ते देशे अन्वेषण अनुमार्गणं भवति। तत्र एनं रायिक्वमर्च रुच्छ गच्छ तत्र मार्गणं कुर्वीत्यर्थः। सोऽधस्ताच्छकटस्य पामानं कषमाणमुपोपविवेश तं हाभ्युवाद त्वं नु भगवः सयुग्वा रायिक्वा इत्यहं ह्यर इति ह प्रतिजज्ञे स हा क्षत्ताविदमिति प्रत्ययाय। इत्युक्तः क्षत्ता अन्विष्य तं विजने देशे अधस्ताच्छकटस्य गन्त्र्याः पामानं खर्जुं कषमाणं कण्डूयमानं दृष्ट्वा अयं नूनं सयुग्वा रायिक्वा इति उपसमीपे उपविवेश विनयेनोपविष्टवान्। तं च रायिक्वं ह अभ्युवाद उक्तवान् त्वमसि हे भगवः भगवन् सयुग्वा रायिक्वा इति। एवं पृष्टः अहमस्मि हि अरे इति ह अनादर एव प्रतिजज्ञे अभ्युपगतवान्। स तं विज्ञाय अविदं विज्ञातवानस्मीति प्रत्ययाय प्रत्यागत इत्यर्थः। इति प्रथमखण्डभाष्यम्। द्वितीयः खण्डः तदु ह जानश्रुतिः पौत्रायणः षट्शतानि गवां निष्कमश्वतरीरथं तदादाय प्रतिचक्रमे तं हाभ्युवाद। तत्र ऋषेर्गार्हस्थ्यं प्रति अभिप्रायं बुद्ध्वा धनार्थितां चौ ह एव जानश्रुतिः पौत्रायणः षट्शतानि गवां निष्कं कण्ठहारम् अश्वतरीरथम् अश्वतरीभ्यां युक्तं रथं तदादाय धनं गृहीत्वा प्रतिचक्रमे रायिक्वं प्रति गतवान्। तं च गत्वा अभ्युवाद ह अभ्युक्तवान् रायिक्वेमानि षट्शतानि गवामयं निष्कोऽयमश्वतरीरथो नु म एतां भगवो देवता शाधि यां देवतामुपास्स इति। हे रायिक्वा गवां षट्शतानि इमानि तुभ्यं मया आनीतानि। अयं निष्कः अश्वतरीरथश्चायं एतद्धनमादत्स्व। भगवोऽनुशाधि च मे माम् एताम् यां च देवतां त्वमुपास्ये तद्देवतोपदेशेन मामनुशाधीत्यर्थः। तमुह परः प्रत्युवाचाह हारे त्वा शूद्र तवैव सह गोभिरस्त्विति तदु ह पुनरेव जानश्रुतिः पौत्रायणः सहस्रं गवां निष्कमश्वतरीरथं दुहितरं तदादाय प्रतिचक्रमे। तम् एवमुक्तवन्तं राजानं प्रत्युवाच परो रायिक्वः अहेत्ययं निपातो विनिग्रहार्थियोऽन्यत्र
इह त्वनर्थकः एव शब्दस्य पृथक् प्रयोगात्। हारेत्वा हारेण युक्ता इत्वा गन्त्री सेयं हारेत्वा गोभिः सह तवैवास्तु तवैव तिष्ठतु न मम अपर्याप्तेन कर्मार्थमनेन प्रयोजनमित्यभिप्रायः। हे शूद्रेति ननु राजासौ क्षत्रुसम्बन्धात् स ह क्षत्तारमुवाचेत्युक्तम्। विद्याग्रहणाय च ब्राह्मणसमीपोपगमात् शूद्रस्य च अनधिकारात् कथमिदमननुरूपं रैक्वेनोच्यते हे शूद्रेति। तत्र हुराचार्याः हंसवचनश्रवणात् शुगेनमाविवेश। तेन सौ शुचा श्रुत्वा रैक्वस्य महिमानं वा आद्रवतीति ऋषिः आत्मनः परोक्षज्ञतां दर्शयन् शूद्रेत्याहेति। शूद्रवद्वा धनेनैव एवं विद्याग्रहणायोपजागम न च शुश्रूषया न तु जात्यैव शूद्र इति। अपरे पुनराहुः अल्पं धनमाहृतमिति ऋषैव एवमुक्तवान् शूद्रेति। लिङ्गं च बह्वाहरणे उपादानं धनस्येति। तदुह ऋषेर्मतं ज्ञात्वा पुनरेव जानश्रुतिः पौत्रायणो गवां सहस्रमधिकं जायां च ऋषेरभिमतां दुहितरमात्मनः तदादाय प्रतिचक्रमे क्रान्तवान्। तहाभ्युवाद रैक्वेद सहस्रं गवामयं निष्कोयमश्वतरीरथ इयं जायायं ग्रामो यस्मिन्नास्येन्वेव मा भगवः शाधीति। तस्याः मुखमुपोद्गृह्णन्नुवाच जहारे माः शूद्रानेनैव मुखेनालापयिष्यथ इति ते हैते रैक्वपर्णा नाम महावृषेषु यत्र स्म उवास स तस्मै होवाच। रैक्व इदं गवां सहस्रम् अयं निष्कः अयमश्वतरीरथः इयं जाया जायार्थं मम दुहित आनीत अयं च ग्रामः यस्मिन्नास्ये तिष्ठसि स च त्वदर्थे मया कल्पितः। तदेतत्सर्वमादाय अनुषाध्येव मां हे भगवः। इत्युक्तः तस्या जायार्थमानीताया राज्ञो दुहितुः ह एव मुखन्द्वारं विद्याया दाने तीर्थम् उपोद्गृह्णन् जानन्नित्यर्थः। ब्रह्मचारी धनदायी मेधावी श्रोत्रियः प्रियः। विद्यया वा विद्यां प्राह तीर्थानि षण्मम इति विद्याया वचनं विज्ञायते हि। एवं जानन् उपोद्गृह्णन् उवाच उक्तवान्। आजहार आहृतवान् भवान् इमाः गाः यच्चान्यद्धनं तत्साध्वीति वाक्यशेषः शूद्रेति पूर्वोक्तानुकृतिमात्रं न तु कारणान्तरापेक्षया पूर्ववत्। अनेनैव मुखेन विद्याग्रहणतीर्थेन आलापयिष्यथाः आलापयसीति मां भाणयसीत्यर्थः। ते ह एते ग्रामा रैक्वपर्णा नाम विख्याता महावृषेषु देशेषु यत्र येषु ग्रामेषु उवास उषितवान् रैक्वः। तान् सौ ग्रामानदादस्मै रैक्वाय राजा। तस्मै राज्ञे धनं दत्तवते ह किल उवाच विद्यां सह रैक्वः। इति द्वितीयखण्डभाष्यम्।
तृतीयः खण्डः वायुर्वाव संवर्गो यदा वा अग्निरुद्वायति वायुमेवाप्येति यदा सूर्योस्तमेति वायुमेवाप्येति यदा चन्द्रोस्तमेति वायुमेवाप्येति। वायुर्वाव संवर्गः वायुर्बाह्यः वावेत्यवधारणार्थः संवर्जनात्संग्रहणात्संग्रसनाद्वा संवर्गः। वक्ष्यमाणा अग्न्याद्या देवता आत्मभावमापादयतीत्यतः संवर्गः संवर्जनाख्यो गुणो ध्येयो वायोः कृतायान्तर्भावदृष्टान्तात्। कथं संवर्गत्वं वायोरिति? आह यदा यस्मिन् काले वै अग्निः उद्वायति उद्वासनं प्राप्नोति उपशाम्यति तदा असौ अग्निः वायुमेव अप्येति वायुस्वाभाव्यमपि गच्छति। तथा यदा सूर्योस्तमेति वायुमेवाप्येति यदा चन्द्रोस्तमेति वायुमेवाप्येति। ननु कथं सूर्याचन्द्रमसोः स्वरूपावस्थितयोः वायौ अपि गमनं? नैष दोषः। अस्तमने अदर्शनप्राप्तेः वायुनिमित्तत्वात्। वायुना हि अस्तं नीयते सूर्यः चलनस्य वायुकार्यत्वात्। अथवा प्रलये सूर्याचन्द्रमसोः स्वरूपभ्रंशे तेजोरूपयोर्वायावेव अपि गमनं स्यात्। यदा प उच्छुष्यन्ति वायुमेवापीयन्ति वायुर्ह्येवैतान् सर्वान् संवृङ्क्त इत्यधिदैवतम्। तथा यदा आपः उच्छुष्यन्ति उच्छोषमाप्नुवन्ति तदा वायुमेव अपीयन्ति। वायुर्हि यस्मादेव एतान् अग्न्याद्यान् महाबलान् संवृङ्क्ते। अतो वायुः संवर्गगुण उपास्य इत्यर्थः। इत्यधिदैवतं देवतासु संवर्गदर्शनमुक्तम्। अथाध्यात्मं प्राणो वाव संवर्गः स यदा स्वपिति प्राणमेव वाग्प्येति प्राणं चक्षुः प्राणश्रोत्रं प्राणं मनः प्राणो ह्येवैतान् सर्वान् संवृङ्क्त इति। अथ अनन्तरम् अध्यात्मम् आत्मनि संवर्गदर्शनमिदमुच्यते। प्राणः मुख्यः वाव संवर्गः। स पुरुषः यदा यस्मिन् काले स्वपिति तदा प्राणमेव वाग्प्येति वायुमिवाग्निः। प्राणं चक्षुः प्राणं श्रोत्रं प्राणं मनः प्राणो हि यस्मादेवैतान् वागादीन् सर्वान् संवृङ्क्त इति। तौ वा एतौ द्वौ संवर्गौ वायुरेव देवेषु प्राणः प्राणेषु। तौ वा एतौ द्वौ संवर्गौ संवर्जनगुणौ वायुरेव देवेषु संवर्गः प्राणः प्राणेषु वागादिषु मुख्यः। अथः शौनकं च कापेयमभिप्रतारिणं च काक्षसेनीं परिविश्यमाणौ ब्रह्मचारी बिभीक्षे तस्मौ ह न ददतुः। अथ एतयोः स्तुत्यर्थम् इयमाख्यायिका आरभ्यते। हेत्य इति ह्यर्थः। शौनकं च शुनकस्यापत्यं शौनकं कापेयं कपिगोत्रमभिप्रतारिणं च नामतः कक्षसेनस्यापत्यं काक्षसेनीं भोजनायोपविष्टौ परिविश्यमाणौ सूपकारैः ब्रह्मचारी ब्रह्मविच्छौण्डो बिभीक्षे भीक्षितवान्।
ब्रह्मचारिणो ब्रह्मविन्मानितं बुद्ध्वा तं जिज्ञासमानौ तस्मै भिक्षां न ददतुः न दत्तवन्तौ हा किमयं वक्ष्यतीति। स होवाच महात्मनश्चतुरो देव एकः कः स जगार भुवनस्य गोपास्तं कापेय नाभिपश्यन्ति मर्त्या अभिप्रतारिन् बहुधा वसन्तं यस्मै वा एतदन्नं तस्मा एतन्न दत्तमिति। स ह उवाच ब्रह्मचारी महात्मनश्चतुर इति द्वितीया बहुवचनम्। देव एकः अग्न्यादीन् वायुर्वागादीन् प्राणः। कः सः प्रजापतिः जगार ग्रसितवान्। कः स जागरेति प्रश्नमेके। भुवनस्य भवन्त्यस्मिन् भूतानीति भुवनं भूरादिः सर्वो लोकः तस्य गोपाः गोपायिता रक्षिता गोप्तेत्यर्थः। तं कं प्रजापतिं हे कापेय नाभिपश्यन्ति न जानन्ति मर्त्याः मरणधर्माणो विवेकिनो वा हे अभिप्रतारिन् बहुधा अध्यात्माधिदैवताधिभूतप्रकारैः वसन्तम्। यस्मै वै एतदहन्यहनि अन्नम् अदनायाह्रियते संस्क्रियते च तस्मै प्रजापतये एतदन्नं न दत्तमिति। तदुह शौनकः कापेयः प्रतिमन्वानः प्रत्ययात्मा देवानां जनिता प्रजानां हिरण्यदा अष्ट्रो बभ्सोऽनसूरिर्महान्तमस्य महिमानमाहुरनद्यमानो यदनन्नमत्तीति वै वयं ब्रह्मचारिण्येदमुपास्महे। दत्तास्मै भिक्षामिति। तदुह ब्रह्मचारिणो वचनं शौनकः कापेयः प्रतिमन्वानः मनस आलोचयन् ब्रह्मचारिणं प्रत्ययाय आजगाम। गत्वा च आह यं त्वमवोचः नाभिपश्यन्ति मर्त्या इति। तं वयं पश्यामः। कथम्? आत्मा सर्वस्य स्थावरजङ्गमस्य किञ्च देवानामज्ञादीनाम् आत्मनि संहृत्य ग्रसित्वा पुनर्जनयिता उत्पादयिता वायुरूपेणाधिदैवतमज्ञादीनाम् अध्यात्मं च प्राणरूपेण वागादीनां प्रजानां च जनिता। अथवा आत्मा देवानामग्निवागादीनां जनिता प्रजानां स्थावरजङ्गमानां हिरण्यदंष्ट्रः अमृतदंष्ट्रः अभग्नदंष्ट्र इति यावत् बभसो भक्षणशीलः अनसूरिः सूरिर्मेधावी न सूरिरसूरिस्तत्प्रतिषेधो न सूरिः सूरिरेवेत्यर्थः। महान्तमतिप्रमाणमप्रमेयमस्य प्रजापतेर्महिमानं विभूतिम् आहुर्ब्रह्मविदः। यस्मात् स्वयमन्यैरनद्यमानः अभक्ष्यमाणः यदनन्नम् अग्निवागादिदेवतारूपम् अत्ति भक्षयतीति वा इति निरर्थकः। वयं हे ब्रह्मचारिन् इदम् एवं यथोक्तलक्षणं ब्रह्म वयम उपास्महे। वयमिति व्यवहितेन सम्बन्धः। अन्येन वयमिदमुपास्महे। किं तर्हि? परमेव ब्रह्म उपास्महे इति वर्णयन्ति। दत्तास्मै भिक्षामित्यवोचद्भृत्यान्। तस्मा ऊह ददुस्ते वा एते पञ्चान्ये दश सन्तस्तत्कृतं तस्मात् सर्वासु दिक्ष्वन्नमेव दश कृत सैष विराडन्नादि तयेद सर्वं दृष्ट सर्वमस्येदं दृष्टं भवत्यन्नादो भवति य एवं वेद य एवं वेद।
तस्मौ ह ददुः ते हि भिक्षाम् ते वै ये ग्रस्यन्ते अज्ञादयः यश्च तेषां ग्रसिता वायुः पञ्चान्ये वागादिभ्यः तथा अन्ये तेभ्यः पञ्चाध्यात्मं वागादयः प्राणश्च ते सर्वे 10 भवन्ति संख्यया 10 सन्तः तत्कृतं भवति ते चतुर्क एकायः एवं चत्वारस्त्राङ्कायः एवं त्रयोपरे द्व्यङ्कायः एवं द्वावन्यावेकाङ्कायः एवमेकोन्यः इत्येवं 10 सन्तः तत्कृतं भवति। यत एवं तस्मात् सर्वासु दिक्षु 10 स्वप्यज्ञाद्या वागाद्याश्च 10 संख्यासामान्यादन्नमेव 10 अक्षरा विराट् विराडन्नम् इति हि श्रुतिः। अतोऽन्नमेव 10 संख्यत्वात् तत एव 10 कृतं कृतेऽन्तर्भावात् चतुर्कायत्वेनेत्यवोचाम। सैषा विराट् 10 संख्या सती अन्नं च अन्नादि अन्नादिनी च कृतत्वेन कृते हि 10 संख्या अन्तर्भूता अतोऽन्नमन्नादिनी च सा तथा विद्वान् 10 देवतात्मभूतः सन् विराट्त्वेन 10 संख्यया अन्नं कृतसंख्यया अन्नादि च तया अन्नान्नादिन्या इदं सर्वं जगत् 10 दिक्संस्थं दृष्टं कृतसंख्याभूतया उपलब्धम्। एवंविधः अस्य सर्वं कृतसंख्याभूतस्य 10 दिक्सम्बद्धं दृष्टम् उपलब्धं भवति। किञ्च अन्नादश्च भवति। य एवं वेद यथोक्तदर्शी द्विरभ्यासः उपासनसमाप्त्यर्थः इति तृतीयखण्डभाष्यम्। चतुर्थः खण्डः सत्यकामो ह जाबालो जबालां मातरमामन्त्रयाञ्चक्रे ब्रह्मचर्यं भवति विवत्स्यामि किङ्गोत्रोऽन्वहमस्मीति। सर्वं वागाद्यज्ञादि च अन्नान्नादत्वसंस्तुतं जगदेकीकृत्य षोडशधा प्रविभज्य तस्मिन् ब्रह्मदृष्टिविधातवेत्यारभ्यते। श्रद्धातपसोर्ब्रह्मोपासनाङ्गत्वप्रदर्शनाय आख्यायिका। सत्यकामो ह नामतः ह शब्द ऐतिह्यार्थः। जबालाय अपत्यं जाबालः जबालां स्वां मातरम् आमन्त्रयाञ्चक्रे आमन्त्रितवान्। ब्रह्मचर्यं स्वाध्यायग्रहणाय हे भवति विवत्स्यामि आचार्यकुले। किङ्गोत्रोऽहं किमस्य मम गोत्रं सोऽहं किङ्गोत्रो नु अहमस्मीति। स हैनमुवाच नाहमेतद्वेद तात यद्गोत्रस्त्वमसि बह्वहं चरन्ति परिचारिणि यौवने त्वामलभे साहमेतन्न वेद यद्गोत्रस्त्वमसि जबाला तु नामाहमस्मि सत्यकामो नाम त्वमसि स सत्यकाम एव जाबालो ब्रवीथ इति। एवं पृष्टा जबाला सा एनं पुत्रमुवाच नाहमेतत् तव गोत्रं वेद। हे तात यद्गोत्रस्त्वमसि कस्मान्न वेत्सीत्युक्ता आह बहु भर्तृगृहे परिचर्याजातमतिथ्यभ्यागतादि चरन्ति अहं परिचारिणी परिचरन्तीति परिचरणशीलैवाहम्। परिचरणचित्ततया गोत्रादिस्मरणे मम मनो नाभूत्। यौवने च तत्काले त्वामलभे लब्धवत्यस्मि। तदैव ते पितोपरतः
अतो नाथा अहं साहमेतन्न वेद यद्गोत्रस्त्वमसि जबाला तो नामाहमस्मि सत्यकामो नाम त्वमसि स त्वं सत्यकाम एवाहं जाबालोऽस्मीत्याचार्याय ब्रवीथाः यद्याचार्येण पृष्ट इत्यभिप्रायः। सः हारिद्रुमतं गौतममेत्योवाच ब्रह्मचर्यं भगवति वत्स्याम्युपेयां भगवन्तमिति। त होवाच किङ्गोत्रो नु सौम्यासीति स होवाच नाहमेतद्वेद भो यद्गोत्रोऽहमस्म्यपृच्छं मातरं सा मा प्रत्यब्रवीद्बह्वहं चरन्ति परिचारिणि यौवने त्वामलभे साहमेतन्न वेद यद्गोत्रस्त्वमसि जबाला तो नामाहमस्मि सत्यकामो नाम त्वमसीति सोऽहं सत्यकामो जाबालोऽस्मि भो इति। सः सत्यकामः हारिद्रुमतं हरिद्रुमतोपत्यं हारिद्रुमतं गौतमं गोत्रतः एत्य गत्वा उवाच ब्रह्मचर्यं भगवति पूजावति त्वयि वत्स्यामि अतः उपेयामुपगच्छेयं शिष्यतया भगवन्तम् इत्युक्तवन्तम्। तं ह उवाच गौतमः किङ्गोत्रः नु सौम्य असीति विज्ञातकुलगोत्रः शिष्य उपनेतव्यः इति पृष्टः प्रत्याह सत्यकामः। सः उवाच नाहमेतद्वेद भो यद्गोत्रोऽहमस्मि किं तु अपृच्छं पृष्टवानस्मि मातरम् स मया पृष्टा मां प्रत्यब्रवीन्माता बह्वहं चरन्तीत्यादि पूर्ववत्। तस्य अहं वचः स्मरामि सोऽहं सत्यकामो जाबालोऽस्मि भो इति। त होवाच नैतद्ब्राह्मणो विवक्तुमर्हति समिध सौम्याहरोप त्वानेशेन सत्यादगा इति तमुपनीय कृशानामबलानां चतुःशता गा निराकृत्योवाचेमाह सौम्यानुसंव्रजेति त अभिप्रस्थापयन्नुवाच नासहस्रेणावर्तेयेति सः वर्षगणं प्रोवास ता यदा सहस्र सम्पेदुः। तं ह उवाच गौतमः नैतद्वचः अब्राह्मणे विशेषेण वक्तुमर्हति आर्जवार्थसंयुक्तम्। रुजावो हि ब्राह्मणा नेतरे स्वभावतः यस्मान्न सत्यात् ब्राह्मणजातिधर्मात् अगाः नापेतवानसि अतः ब्राह्मणं त्वामुपनेष्ये। अतः संस्कारार्थं होमाय समिधं सौम्य आहरा इत्युक्त्वा तमुपनीय कृशानामबलानां गोयूथान्निराकृत्य अपकृष्य चतुःशता चत्वारिशतानि गवाम् उवाच इमाः गाः सौम्य अनुसंव्रज अनुगच्छ। इत्युक्तः त अरण्यं प्रत्यभिप्रस्थापयन्नुवाच नासहस्रेण अपूर्णेन सहस्रेण नावर्तेय न प्रत्यागच्छेयम्। स एवमुक्त्वा गाः अरण्यं तृणोदकबहुलं द्वन्द्वरहितं प्रवेश्य सः वर्षगणं दीर्घं प्रोवास प्रोषितवान्। ताः सम्यग् गावः रक्षिताः यदा यस्मिन् काले सहस्रं सम्पेदुः सम्पन्ना बभूवुः। इति चतुर्थखण्डभाष्यम्।
पंचमः खण्डः अथ हैनमृषभोऽभ्युवाद सत्यकाम इति भगव इति ह प्रतिशुश्राव प्राप्ताः सौम्य सहस्र स्मः प्रापयन् आचार्यकुलम्। तमेतं श्रद्धातपोभ्यां सिद्धं वायुदेवता दिक्संबन्धिनी तुष्टा सती ऋषभमनुप्रविश्य ऋषभभावमापन्ना अनुग्रहाय अथ येन वृषभोऽभ्युवाद अभ्युक्तवान् सत्यकाम इति सम्बोध्य तम् असौ सत्यकामो भगव इति ह प्रतिशुश्राव प्रतिवचनं ददौ। प्राप्ताः सौम्य सहस्रं स्मः। पूर्णा तव प्रतिज्ञा। अतः प्रापय नः अस्मानाचार्यकुलम्। ब्रह्मणश्च ते पादं ब्रवाणीति ब्रवीतु मे भगवानिति तस्मै होवाच प्राची दिक्कला प्रतीची दिक्कला दक्षिणा दिक्कलोदीची दिक्कलैष वै सौम्य चतुष्कलः पादो ब्रह्मणः प्रकाशवान्नाम। किंच अहं ब्रह्मणः परस्य ते तुभ्यं पादं ब्रवाणि कथयामि इत्युक्तः प्रत्युवाच ब्रवीतु कथयतु मे मह्यं भगवान् इत्युक्तः ऋषभः तस्मै सत्यकामाय ह उवाच प्राची दिक्कला ब्रह्मणः पादस्य चतुर्थो भागः। तथा प्रतीची दिक्कला दक्षिणा दिक्कला उदीची दिक्कला। एष वै सौम्य ब्रह्मणः पादः चतुष्कलः चतस्रः कला अवयवा यस्य सोऽयं चतुष्कलः पादो ब्रह्मणः प्रकाशवान्नाम प्रकाशवानित्येव नाम अभिधानं यस्य। तथोत्तरेऽपि पादास्त्रयश्चतुष्कला ब्रह्मणः स य एतमेवं विद्वांश्चतुष्कलं पादं ब्रह्मणः प्रकाशवानित्युपास्ते प्रकाशवानस्मिन् लोके भवति प्रकाशवतो ह लोकाञ्जयति य एतमेवं विद्वांश्चतुष्कलं पादं ब्रह्मणः प्रकाशवानित्युपास्ते स यः कश्चिदेवं यथोक्तमेतं ब्रह्मणः चतुष्कलं पादं विद्वान् प्रकाशवानित्यनेन गुणेन विशिष्टम् उपास्ते तस्येदं फलं प्रकाशवानस्मिन् लोके भवति प्रख्यातो भवतीत्यर्थः। तथा अदृष्टं फलं प्रकाशवतः ह लोकान् देवादिसम्बन्धिनः मृतः सञ्जयति प्राप्नोति। य एतमेवं विद्वान् चतुष्कलं पादं ब्रह्मणः प्रकाशवानित्युपास्ते। इति पंचमखण्डभाष्यम्। षष्ठः खण्डः अग्निष्टे पादं वक्तेति स ह श्वोभूते गा अभिप्रस्थापयाञ्चकार ता यत्राभि सायं बभूवुस्तत्राग्निमुपसमाधाय गा उपरुध्य समिधमाधाय पश्चादग्नेः प्राणुपोपविवेश। सोऽग्निः ते पादं वक्तेत्युपरराम ऋषभः। सः सत्यकामः ह श्वोभूते परे द्युः नैत्यकं नित्यं कर्म कृत्वा गाः अभिप्रस्थापयाञ्चकार आचार्यकुलं प्रति। ताः शनैश्चरन्त्यः आचार्यकुलाभिमुख्यः प्रस्थिताः यत्र यस्मिन् काले देशेऽभि सायं निशायामभिसम्बभूवुः एकत्राभिमुख्यः सम्भूताः। तत्राग्निमुपसमाधाय गा उपरुध्य समिधमाधाय पश्चादग्नेः प्राङ्मुखः उपविवेश ऋषभवचो ध्यायन्।
तमग्निरभ्युवाद सत्यकाम इति भगव इति ह प्रतिशुश्राव। तमग्निरभ्युवाद सत्यकाम इति संबोध्य तम असौ सत्यकामो भगव इति ह प्रतिशुश्राव प्रतिवचनं ददौ। ब्रह्मणः सौम्य ते पादं ब्रवाणीति ब्रवीतु मे भगवानिति तस्मै होवाच। पृथिवी कलान्तरिक्षं कला द्यौः कला समुद्रः कलैष वै सौम्य चतुष्कलः पादो ब्रह्मणोऽनन्तवान्नाम। ब्रह्मणः सौम्य ते पादं ब्रवाणीति ब्रवीतु मे भगवानिति तस्मै ह उवाच। पृथिवी कला अन्तरिक्षं कला द्यौः कला समुद्रः कलेत्यात्मगोचरमेव दर्शनमग्निरब्रवीत्। एष वै सौम्य चतुष्कलः पादो ब्रह्मणोऽनन्तवान्नाम। स य एतमेवं विद्वा शचतुष्कलं पादं ब्रह्मणोऽनन्तवानित्युपास्तेऽनन्तवानस्मिन् लोके भवत्यनन्तवतो ह लोकाञ्जयति। य एतमेवं विद्वा शचतुष्कलं पादं ब्रह्मणोऽनन्तवानित्युपास्ते स यः कश्चित् यथोक्तं पादमनन्तवत्वेन गुणेनोपास्ते स तथैव तद्गुणो भवत्यस्मिन् लोके। मृतश्च अनन्तवतो ह लोकान् स जयति। य एतमेवमित्यादि पूर्ववत्। इति षष्ठखण्डभाष्यम्। सप्तमः खण्डः ह सस्ते पादं वक्तेति स ह श्वोभूते गा अभिप्रस्थापयाञ्चकार ता यत्राभिसायं बभूवुस्तत्राग्निमुपसमाधाय गा उपारुध्य समिधमाधाय पश्चादग्नेः प्राणुपोपविवेश। तः स उपनिपत्याभ्युवाद सत्यकाम इति भगव इति ह प्रतिशुश्राव। सोऽग्निः हंसः ते पादं वक्तेत्युक्त्वा उपरराम। हंस आदित्यः शौक्ल्यात्पतनसामान्याच्च स ह श्वोभूते इत्यादि समानम्। ब्रह्मणः सौम्य ते पादं ब्रवाणीति ब्रवीतु मे भगवानिति तस्मै होवाचाग्निः कला सूर्यः कला चन्द्रः कला विद्युत्कलैष वै सौम्य चतुष्कलः पादो ब्रह्मणो ज्योतिष्मान्नाम। स य एतमेवं विद्वा शचतुष्कलं पादं ब्रह्मणो ज्योतिष्मानित्युपास्ते ज्योतिष्मानस्मिन् लोके भवति ज्योतिष्मतो ह लोकाञ्जयति। य एतमेवं विद्वा शचतुष्कलं पादं ब्रह्मणो ज्योतिष्मानित्युपास्ते। अग्निः कला सूर्यः कला चन्द्रः कला विद्युत्कलैष वै सौम्येति ज्योतिर्विषयमेव च दर्शनं प्रोवाच। अतो हंसस्य आदित्यत्वं प्रतीयते। विद्वत्फलं ज्योतिष्मान् दीप्तियुक्तोऽस्मिन् लोके भवति। चन्द्रादित्यादीनां ज्योतिष्मता एव च मृत्वा लोकान् जयति। समानमुत्तरम्। इति सप्तमखण्डभाष्यम्। अष्टमः खण्डः मद्गुष्टे पादं वक्तेति स ह श्वोभूते गा अभिप्रस्थापयाञ्चकार ता यत्राभिसायं बभूवुस्तत्राग्निमुपसमाधाय गा उपरुध्य समिधमाधाय पश्चादग्नेः प्राणुपोपविवेश। हंसोऽपि मद्गुष्टे पादं वक्तेत्युपरराम। मद्गुः उदकचरः पक्षी।
स च अपसंबंधात् प्राणः सः श्वोभूते इत्यादि पूर्ववत्। तं मद्गुरुपनिपत्याभ्युवाद सत्यकाम इति भगव इति ह प्रतिशुश्राव। ब्रह्मणः सौम्य ते पादं ब्रवाणीति ब्रवीतु मे भगवानिति तस्मै होवाच। प्राणः कला चक्षुः कला श्रोत्रं कला मनः कलैष वै सौम्य चतुष्कलः पादो ब्रह्मण आयतनवान्नाम। स च मद्गुः प्राणः स्वविषयमेव च दर्शनमुवाच। प्राणः कलेत्याद्यायतनवानित्येवं नाम। आयतनं नाम मनः सर्वकरणोपहृतानां भोगानां तद्यस्मिन् पादे विद्यत इत्यायतनवान्नाम पादः। स य एतमेवं विद्वा शचतुष्कलं पादं ब्रह्मण आयतनवानित्युपास्त। आयतनवानस्मिन्लोके भवत्यायतनवतो ह लोकाञ्जयति। य एतमेवं विद्वा शचतुष्कलं पादं ब्रह्मण आयतनवानित्युपास्ते। तं पादं तथैवोपास्ते यः स आयतनवान् आश्रयवानस्मिन्लोके भवति। आयतनवत एव सावकाशाल्लोकान् मृतो जयति। य एतमेवमित्यादि पूर्ववत्। इति अष्टमखण्डभाष्यम्। नवमः खण्डः प्रापाहाचार्यकुलं तमाचार्योऽभ्युवाद सत्यकाम इति भगव इति ह प्रतिशुश्राव। स एवं ब्रह्मवित् सन् प्रापः प्राप्तवानाचार्यकुलं तमाचार्योऽभ्युवाद सत्यकाम इति भगव इति ह प्रतिशुश्राव। ब्रह्मविदिव वै सौम्य भासि को नु त्वानुशशासेत्यन्ये मनुष्येभ्य इति ह प्रतिजज्ञे भगवास्त्वेव मे कामे ब्रूयात्। ब्रह्मविदिव वै सौम्य भासि प्रसन्नेन्द्रियः प्रहसितवदनश्च निश्चिन्तः कृतार्थो ब्रह्मविद्भवति। अत आह आचार्यो ब्रह्मविदिव भासीति। कोन्वीति वितर्कयन्नुवाच कस्त्वामनुशशासेति। स च आह सत्यकामः अन्ये मनुष्येभ्यः देवता मामनुशिष्टवत्यः। कोऽन्यो भगवच्छिष्यं मां मनुष्यः सन् अनुशासितुमुत्सहेतेत्यभिप्रायः। अतोऽन्ये मनुष्येभ्य इति ह प्रतिजज्ञे प्रतिज्ञातवान्। भगवांस्त्वेव मे कामे ममेच्छायां ब्रूयात् किमन्यैरुक्तेन। नाहं तद्गणयामीत्यभिप्रायः। श्रुत ह्येव मे भगवद्दृशेभ्य आचार्याद्धैवा विद्या विदिता साधिष्ठं प्रापतीति तस्मै हैतदेवोवाचात्र ह न किञ्चन वीयायेति वीयायेति। किञ्च श्रुतं हि यस्मात् मम विद्यते एवास्मिन्नर्थे भगवद्दृशेभ्यो भगवत्समेभ्यः ऋषिभ्यः। आचार्याद्धैव विद्या विदिता साधिष्ठं साधुतमत्वं प्रापति प्राप्नोति। अतो भगवानेव ब्रूयादित्युक्तः आचार्यः अब्रवीत् तस्मै तामेव दैवतैरुक्तां विद्याम्। अत्र ह न किञ्चन षोडशकलविद्यायाः किञ्चिदेकदेशमात्रमपि न वीयाय न विगतमित्यर्थः। द्विरभ्यासो विद्यापरिसमाप्त्यर्थः। इति नवमखण्डभाष्यम्।
दशमः खण्डः पुनर्ब्रह्मविद्यां प्रकारान्तरेण वक्ष्यामीत्यारभते गतिं च तद्विदोऽग्निविद्यां च। आख्यायिका पूर्ववच्छ्रद्धतपसोर्ब्रह्मविद्यासाधनत्वप्रदर्शनार्थ उपकोसलो ह वै कामलायनः सत्यकामे जाबाले ब्रह्मचर्यमुवास तस्य ह 12 वर्षाण्यग्नीन् परिचचार सः स्मान्यानन्तेवासिनः समावर्तयस्ताः स्मैव न समावर्तयति। उपकोसलो ह वै नामतः कमलस्यापत्यं कामलायनः सत्यकामे जाबाले ब्रह्मचर्यमुवास तस्य ह ऐतिह्यार्थः तस्य आचार्यस्य 12 वर्षाणि अग्नीन् परिचचार अग्नीनां परिचरणं कृतवान्। सः स्म आचार्यः अन्यान् ब्रह्मचारिणः स्वाध्यायं ग्राहयित्वा समावर्तयन् तमेवोपकोसलमेकं न समावर्तयति स्म। तं जायोवाच तप्तो ब्रह्मचारी कुशलमग्नीन् परिचचारीन्मा त्वाग्नयः परिप्रवोचन् प्रबृह्य स्म इति तस्मै हाप्रोच्यैव प्रवासाञ्चक्रे। तम् आचार्यं जाया उवाच तप्तो ब्रह्मचारी कुशलं सम्यक् अग्नीन् परिचचारीत् परिचरितवान्। भगवांश्च अग्निषु भक्तं न समावर्तयति। अतः अस्मद्भक्तं न समावर्तयतीति ज्ञात्वा त्वाम् अग्नयः मा परिप्रवोचन् गर्हां तव मा कुर्युः। अतः प्रब्रूहि अस्मै विद्यामिष्टम् उपकोसलायेति। तस्मै एवं जायया उक्तोऽपि ह अप्रोच्यैव अनुक्त्वैव किञ्चित् प्रवासाञ्चक्रे प्रवसितवान्। सः व्याधिना नशितुं दध्रे तमाचार्यजायोवाच ब्रह्मचारिन्नशान किं नु नाश्नासीति स होवाच बहव इमेऽस्मिन् पुरुषे कामनानात्यया व्याधिभिः प्रतिपूर्णोऽस्मि नाशिष्यामीति। सः उपकोसलः व्याधिना मानसेन दुःखेन अनशितुम् अनशनं कर्तुं दध्रे धृतवान् मनः। तं तूष्णीमग्न्यागारेव स्थितम् आचार्यजायोवाच हे ब्रह्मचारी नाशान भुङ्क्ष्व। किं नु कस्मान्नु कारणान्नाश्नासि इति। सः उवाच बहवः अनेकेऽस्मिन् पुरुषे कृतार्थे प्राकृते कामाः इच्छाः कर्तव्यं प्रति नाना अत्ययः अतिगमनं येषां व्याधीनां कर्तव्यचिन्तानां ते नानात्ययाः व्याधयः कर्तव्यताप्राप्तिनिमित्तानि चित्तदुःखानीत्यर्थः। तैः प्रतिपूर्णोऽस्मि अतो नाशिष्यामीति। अथ हाग्नयः समुदिरे तप्तो ब्रह्मचारी कुशलं नः पर्यचारीद्धन्ता स्मै प्रब्रवामेति तस्मै होचुः प्राणो ब्रह्म कं ब्रह्म खं ब्रह्मेति। उक्त्वा तूष्णीम्भूते ब्रह्मचारिणी। अथ अग्नयः शुश्रूषयावर्जिताः कारुण्याविष्टाः सन्तः त्रयोऽपि समुदिरे सम्भूयोक्तवन्तः हन्त इदानीम् अस्मै ब्रह्मचारिणे अस्मद्भक्ताय दुःखिताय तपस्विने श्रद्दधानाय सर्वेऽनुशास्मः अनुप्रब्रवाम ब्रह्मविद्याम् इति एवं सम्प्रधार्य
तस्मै ह ऊचुः उक्तवन्तः प्राणो ब्रह्म कं ब्रह्म खं ब्रह्मेति। स होवाच विजानाम्यहं यत् प्राणो ब्रह्म कं च तु खं च न विजानामीति ते होचुर्यद्वा वा कं तदेव खं यदेव खं तदेव कमिति प्राणं च हास्मै तदाकाशं चोचुः। स ह उवाच ब्रह्मचारी विजानाम्यहं यद्भवद्भिरुक्तं प्रसिद्धपदार्थकत्वात् प्राणो ब्रह्मेति। सः यस्मिन् सति जीवनं यदपगमे च न भवति तस्मिन् वायुविशेषे लोके रूढः अतः युक्तं ब्रह्मत्वं तस्य तेन प्रसिद्धपदार्थकत्वाद्विजानाम्यहं यत् प्राणो ब्रह्मेति। कं च तु खं च न विजानामीति। ननु कङ्खं शब्दयोरपि सुखाकाशविषयत्वेन प्रसिद्धपदार्थकत्वमेव कस्माद् ब्रह्मचारिणो ज्ञानं नूनं सुखस्य कं शब्दवाच्यस्य क्षणप्रध्वंसित्वात् खं शब्दवाच्यस्य च आकाशस्याचेतनस्य कथं ब्रह्मत्वमिति मन्यते। कथं च भगवतां वाक्यमप्रमाणं स्यादिति अतो न विजानामीत्याह। तम् एवमुक्तवन्तं ब्रह्मचारिणं ते ह अग्नय ऊचुः यद्वा व यदेव वयं कम् अवोचाम तदेव खम् आकाशम् इत्येवं खेन विशेष्यमाणं कं विषयेन्द्रियसंयोगजात् सुखानिवर्तितं स्यात् नीलेनेव विशेष्यमाणमुत्पलं रक्तादिभ्यः। यदेव खम् इत्याकाशमवोचाम तदेव च कं सुखमिति जानीहि। एवं च सुखेन विशेष्यमाणं खं भौतिकादचेतनात् खानिवर्तितं स्यात् नीलोत्पलवदेव। सुखमाकाशस्थं नेतरलौकिकम् आकाशं च सुखाश्रयं नेतरद्भौतिकमित्यर्थः। नन्वाकाशं चेत् सुखेन विशेषयितुमिष्टम् अस्त्वन्यतरदेव विशेषणं यद्वा वा कं तदेव खम् इति। अतिरिक्तमितरत् यदेव खं तदेव कमिति पूर्वविशेषणं वा। ननु सुखाकाशयोरुभयोरपि लौकिकसुखाकाशाभ्यां व्यावृत्तिरिष्टेत्यवोचाम। सुखेन आकाशे विशेषिते व्यावृत्तिरुभयोरर्थप्राप्तैवेति चेत् सत्यमेवं। किन्तु सुखेन विशेषितस्यैव आकाशस्य ध्येयत्वं विहितम्। न त्वाकाशगुणस्य विशेषणस्य सुखस्य ध्येयत्वं विहितं स्यात्। विशेषणोपादानस्य विशेष्यनियन्तृत्वेनैवोपक्षयात्। अतः खेन सुखमपि विशेष्यते ध्येयत्वाय कुतश्चैतन्निश्चीयते। कं शब्दस्यापि ब्रह्मशब्दसम्बन्धात् कं ब्रह्मेति। यदि हि सुखगुणविशिष्टस्य खस्य ध्येयत्वं विवक्षितं स्यात् कं खं ब्रह्मेति ब्रूयुः अग्नयः प्रथमम्। न चैवमुक्तवन्तः किं तर्हि कं ब्रह्म खं ब्रह्मेति। अतः ब्रह्मचारिणो मोहापनयनाय कं खं शब्दयोरितरेतरविशेषणविशेष्यत्वनिर्देशो युक्त एव यद्वा वा कमित्यादिः। तदेतदग्निभिरुक्तं वाक्यार्थमस्मद्बोधाय श्रुतिराह प्राणं च ह अस्मै ब्रह्मचारिणे तस्य आकाशः तदाकाशः
प्राणस्य सम्बन्धी आश्रयत्वेन हार्द आकाश इत्यर्थः। सुखगुणवत्वनिर्देशात् तं च आकाशं सुखगुणविशिष्टं ब्रह्म तत्स्थं च प्राणं ब्रह्मसम्पर्कादेव ब्रह्मेत्युभयं प्राणं च आकाशं च समुच्चित्य ब्रह्मणि ऊचुः अग्नय इति 10खण्डभाष्यम्। 11 खण्डः अथ हैनं गार्हपत्योऽनुशशास पृथिव्यग्निरन्नमादित्य इति य एष आदित्ये पुरुषो दृश्यते सोऽहमस्मि स एवाहमस्मीति। सम्भूयाग्नयः ब्रह्मचारिणे ब्रह्म उक्तवन्तः। अथ अनन्तरं प्रत्येकं स्वस्वविषयां विद्यां वक्तुमारेभिरे। तत्र आदौ एनं ब्रह्मचारिणं गार्हपत्यः अग्निः अनुशशास पृथिव्यग्निरन्नमादित्य इति ममैताश्चतस्रस्तनवः। तत्र य आदित्ये एष पुरुषो दृश्यते सोऽहमस्मि गार्हपत्योऽग्निः। यश्च गार्हपत्योऽग्निः स एवाहमादित्ये पुरुषोऽस्मि इति पुनः परावृत्त्या स एवाहमस्मीति वचनम्। पृथिव्यन्नयोरिव भोज्यत्वलक्षणयोः सम्बन्धो न गार्हपत्यादित्ययोः। अतृत्वपक्तृत्वप्रकाशनधर्म अविशिष्टा इत्यतः एकत्वमेवानयोरत्यन्तम्। पृथिव्यन्नयोस्तु भोज्यत्वेन आभ्यां सम्बन्धः। स य एतमेवं विद्वानुपास्ते पहते पापकृत्यां लोकी भवति सर्वमायुरेति ज्योग्जीवति नास्यावरपुरुषाः क्षीयन्त उप वयं तं भुञ्जामोऽस्मि यश्च लोके मुष्मि यश्च य एतमेवं विद्वानुपास्ते। स यः कश्चिदेवं यथोक्तं गार्हपत्यमग्निम् अन्नान्नादत्वेन चतुर्धा प्रविभक्तम् उपास्ते सोपहते विनाशयति पापकृत्यां पापं कर्म। लोके लोकवांश्चास्मदीयेन लोकेनाग्नेयेन तद्वान् भवति यथा वयम् इह च लोके सर्वं वर्षशतम् आयुरेति प्राप्नोति। ज्योकुज्ज्वलं जीवति नाप्रख्याता इत्येतत्। न च अस्य अवराश्च ते पुरुषाश्च अस्य विदुषः सन्ततिजा इत्यर्थः। न क्षीयन्ते सन्तत्युच्छेदो न भवतीत्यर्थः। किं च तं वयम् उपभुञ्जामः पालयामः अस्मिंश्च लोके जीवन्तम् अमुष्मिंश्च परलोके। य एतमेवं विद्वानुपास्ते यथोक्तं तस्य तत्फलमित्यर्थः। इति 11खण्डभाष्यम्। 12 खण्डः अथ हैनमन्वाहारापचनोऽनुशशासापो दिशो नक्षत्राणि चन्द्रमा इति य एष चन्द्रमसि पुरुषो दृश्यते सोऽहमस्मि स एवाहमस्मीति। स य एतमेवं विद्वानुपास्ते पहते पापकृत्यां लोकी भवति सर्वमायुरेति ज्योग्जीवति नास्यावरपुरुषाः क्षीयन्त उप वयं तं भुञ्जामोऽस्मि यश्च लोके मुष्मि यश्च य एतमेवं विद्वानुपास्ते। अथ हैनम् अन्वाहारापचनः अनुशशास दक्षिणाग्निः आपो दिशो नक्षत्राणि चन्द्रमा इत्येता मम चतस्रस्तनवः चतुर्धा अहमन्वाहारापचने आत्मानं प्रविभज्यावस्थितः।
तत्र य एष चन्द्रमसि पुरुषो दृश्यते सोऽहमस्मि स एवाहमस्मीति पूर्ववत्। अन्नसम्बन्धाज्ज्योतिष्ट्वसामान्याच्च अन्वाहारापचनचन्द्रमसोरेकत्वं दक्षिणदिक्सम्बन्धाच्च अपां नक्षत्राणां च पूर्ववदन्नत्वेनैव सम्बन्धः। नक्षत्राणां चन्द्रमसो भोग्यत्वप्रसिद्धेः अपामन्नोत्पादकत्वादन्नत्वं दक्षिणाग्नेः पृथिवीवद्गार्हपत्यस्य समानमन्यत् इति 12खण्डभाष्यम्। त्रयोदशः खण्डः अथ हैनमाहवनीयोऽनुशशास प्राण आकाशो द्यौर्विद्युदिति य एष विद्युति पुरुषो दृश्यते सोऽहमस्मि स एवाहमस्मीति। स य एतमेवं विद्वानुपास्ते पहते पापकृत्यां लोकी भवति सर्वमायुरेति ज्योग्जीवति नास्यावरपुरुषाः क्षीयन्त उप वयं तं भुञ्जामोऽस्मि यश्च लोके मुष्मि यश्च य एतमेवं विद्वानुपास्ते। अथ हैनमाहवनीयोऽनुशशास प्राण आकाशो द्यौर्विद्युदिति ममाप्येताश्चतस्रस्तनवः। य एष विद्युति पुरुषो दृश्यते सोऽहमस्मीत्यादि पूर्ववत् सामान्यात्। द्यवाकाशयोः स्वाश्रयत्वात् विद्युदाहवनीययोः भोग्यत्वेनैव सम्बन्धः समानमन्यत् इति 13खण्डभाष्यम्। 14 खण्डः ते होचुरुपकोसलैष सौम्य तेस्मद्विद्यात्मविद्या चाचार्यस्तु ते गतिं वक्तेत्याजगाम हास्याचार्यस्तमाचार्योऽभ्युवादोपकोसल इति। ते पुनः सम्भूयोचुः ह उपकोसल एष सौम्य ते तव अस्मद्विद्या अग्निविद्येत्यर्थः। आत्मविद्या पूर्वोक्ता प्राणो ब्रह्म कं ब्रह्म खं ब्रह्मेति च। आचार्यस्तु ते गतिं वक्ता विद्याफलप्राप्तये इत्युक्त्वा उपरिमुरग्नयः। आजगामः अस्य आचार्यः कालेन तं च शिष्यम् आचार्यो अभ्युवाद उपकोसल इति। भगव इति ह प्रतिशुश्राव ब्रह्मविद इव सौम्य ते मुखं भाति को नु त्वानुशशासेति को नु मानुशिष्याद्भो इति हापेव निह्नुत इमे नूनमीदृशा अन्यादृशा इति हाग्निनभ्युदे किं नु सौम्य किल तेवोचन्निति। इदमिति ह प्रतिजज्ञे लोकान्वाव किल सौम्य तेवोचन्नहं तु ते तद्वक्ष्यामि यथा पुष्करपलाश आपो न श्लिष्यन्त एवमेवंविधि पापं कर्म न श्लिष्यत इति ब्रवीतु मे भगवानिति तस्मै होवाच। भगव इति ह प्रतिशुश्राव ब्रह्मविद इव सौम्य ते मुखं प्रसन्नं भाति को नु त्वा अनुशशास इत्युक्तः प्रत्याह को नु मा अनुशिष्यात् अनुशासनं कुर्यात् भो भगवन् त्वयि प्रोषिते इति इह अप इव निह्नुते अपनिह्नुत इवेति व्यवहितेन सम्बन्धः न च अपनिह्नुते न च यथावदग्निभिरुक्तं ब्रवीतीत्यभिप्रायः। कथम् इमे अग्नयः मया परिचरिताः उक्तवन्तः नूनम्
यतस्त्वां दृष्ट्वा वेपमाना इव ईदृशा दृश्यन्ते पूर्वमन्यादृशाः सन्तः इति इह अग्नीनभ्युदे अभ्युक्तवान् काक्वा अग्नीन् किं नु सौम्य किल ते तुभ्यम् अवोचन् अग्नयः इति पृष्टः इत्येवम् इदमुक्तवन्तः इत्येवं ह प्रतिजज्ञे प्रतिज्ञातवान् प्रतीकमात्रं किञ्चित् न सर्वं यथोक्तमग्निभिरुक्तमवोचत् यत आह आचार्याः लोकान् वा पृथिव्यादीन् हे सौम्य किल ते अवोचन् न ब्रह्म साकल्येन अहं तु ते तुभ्यं तद्ब्रह्म यदिच्छसि त्वं श्रोतुं वक्ष्यामि शृणु तस्य मयोच्यमानस्य ब्रह्मणो ज्ञानमाहात्म्यं यथा पुष्करपलाशे पद्मपत्रे आपो न श्लिष्यन्ते एवं यथा वक्ष्यामि ब्रह्म एवंविधि पापं कर्म न श्लिष्यते न सम्बध्यते इति एवमुक्तवती आचार्ये आह उपकोसलः ब्रवीतु मे भगवानिति तस्मै ह उवाच आचार्यः इति 14 15 खण्डः य एषोक्षिणी पुरुषो दृश्यत एष आत्मेति होवाचैतदमृतमभयमेतद्ब्रह्मेति तद्यद्यप्यस्मिन् सर्पिर्वोदकं वा सिञ्चति वर्त्मनि एव गच्छति य एषोक्षिणी पुरुषः दृश्यते निवृत्तचक्षुर्भिर्ब्रह्मचर्यादिसाधनसम्पन्नैः शान्तैर्विवेकिभिः दृष्टिर्द्रष्टा चक्षुषश्चक्षुः इत्यादिश्रुत्यन्तरात् ननु अग्निभिरुक्तं वितथम् यतः आचार्यस्तु ते गतिं वक्ता इति गतिमात्रस्य वक्तेत्यवोचन् भविष्यद्विषया परिज्ञानं च अग्नीनां नैष दोषः सुखाकाशस्यैव अक्षिणी दृश्यत इति द्रष्टुरनुवादात् एष आत्मा प्राणिनामिति ह उवाच एवमुक्तवान् एतत् यदेव आत्मतत्त्वमवोचाम एतदमृतम् अमरणधर्मी अविनाशी अत एवाभयम् यस्य हि विनाशाशङ्का तस्य भयोपपत्तिः तदभावादभयम् अत एव एतद्ब्रह्म बृहदनन्तमिति किञ्च अस्य ब्रह्मणोऽक्षिपुरुषस्य माहात्म्यं तत्र पुरुषस्य स्थाने अक्षिणी यद्यप्यस्मिन् सर्पिर्वोदकं वा सिञ्चति वर्त्मनि एव गच्छति पक्ष्मावेव गच्छति न चक्षुषा सम्बध्यते पद्मपत्रेणेवोदकम् स्थानसप्येतन्माहात्म्यम् किं पुनः स्थानिनोऽक्षिपुरुषस्य निर्जनत्वं वक्तव्यमित्यभिप्रायः एतसंयद्वाम इत्याचक्षत एत हि सर्वाणि वामान्यभिसंयन्ति सर्वाण्येनं वामान्यभिसंयन्ति य एवं वेद एतं यथोक्तं पुरुषं संयद्वाम इत्याचक्षते कस्मात् यस्मादेतं सर्वाणि वामानि वननीयानि सम्भजनीयानि शोभनानि अभिसंयन्ति अभिसंगच्छन्तीत्यतः संयद्वामः तथा एवंविधमेनं सर्वाणि वामान्यभिसंयन्ति य एवं वेद एष एव वामनिरेष हि सर्वाणि वामानि नयति सर्वाणि वामानि नयति य एवं वेद
एष ओ एव वामनिः यस्मादेष हि सर्वाणि वामानि पुण्यकर्मफलानि पुण्यानुरूपं प्राणिभ्यो नयति प्रापयति वहति च आत्मधर्मत्वेन। विदुषः फलं सर्वाणि वामानि नयति य एवं वेद। एष उ एव भामनिरेष हि सर्वेषु लोकेषु भाति सर्वेषु लोकेषु भाति य एवं वेद। एष उ एव भामनिः एष हि यस्मात् सर्वेषु लोकेषु आदित्यचन्द्राग्न्यादिरूपैः भाति दीप्यते तस्य भासा सर्वमिदं विभाति इति श्रुतेः। अतो भामानि नयतीति भामनिः य एवं वेद असावपि सर्वेषु लोकेषु भाति। अथ यदु चैवास्मिञ्छव्यं कुर्वन्ति यदि च नार्चिषमेवाभिसम्भवन्त्यर्चिषो हरः न आपूर्यमाणपक्षमापूर्यमाणपक्षाद्यांशडुद्ङेति मासास्तान्मासेभ्यः संवत्सरा। संवत्सरादादित्यमादित्याच्चन्द्रमसं चन्द्रमसो विद्युतं तत्पुरुषो मानवः स एनान् ब्रह्मा गमयत्येष देवपथो ब्रह्मपथ एतेन प्रतिपद्यमाना इमं मानवमावर्तं नावर्तन्ते नावर्तन्ते। अथेदानीं यथोक्तब्रह्मविदः गतिरुच्यते यत् यदि उ च एव अस्मिन् एवंविधि शव्यं शवकर्मामृते कुर्वन्ति यदि च न कुर्वन्ति ऋत्विजः सर्वथाप्येवंवित् तेन शवकर्मणा अकृतेनापि प्रतिबद्धो न ब्रह्म न प्राप्नोति। न च कृतेन शवकर्मणा अस्य कश्चनाभ्यधिको लोकः न कर्मणा वर्धते नो कनीयान् इति श्रुत्यन्तरात्। शवकर्मण्यनादरं दर्शयन् विद्यां स्तौति न पुनः शवकर्म एवंविधः न कर्तव्यमिति। अक्रियमाणे हि शवकर्मणि कर्मणां फलारम्भे प्रतिबन्धः कश्चिदनुमीयतेऽन्यत्र यत इह विद्याफलारम्भकाले शवकर्म स्याद्वा न वेति विद्यावतः अप्रतिबन्धेन फलारम्भं दर्शयति। ये सुखाकाशमक्षिस्थं संयद्वामो वामनिर्भामनिरित्येवं गुणमुपासते प्राणसहितामग्निविद्यां च तेषामन्यत्कर्म भवतु मा वा भूत् सर्वथा अपि ते अर्चिषमेवाभिसम्भवन्ति अर्चिरभिमानिनीं देवतामभिसम्भवन्ति प्रतिपद्यन्त इत्यर्थः। अर्चिषः अर्चिर्देवताय अहः अहरभिमानिनीं देवताम् अह्नः आपूर्यमाणपक्षं शुक्लपक्षदेवताम् आपूर्यमाणपक्षात् यान्षाण्मासान् उत्तरां दिशं येति सविता तान्मासान् उत्तरायणदेवताम् तेभ्यो मासेभ्यः संवत्सरं संवत्सरदेवताम् ततः संवत्सरादादित्यम् आदित्याच्चन्द्रमसं चन्द्रमसो विद्युतम् तत्तत्रस्थान् तान् पुरुषः कश्चिद् ब्रह्मलोकादेत्य अमानवः मानव्यां सृष्टौ भवः मानवः न मानवः अमानवः स पुरुषः येनान् ब्रह्म सत्यलोकस्थं गमयति गन्तृगन्तव्यगमयितृत्वव्यपदेशेभ्यः सन्मात्र ब्रह्मप्राप्तौ तदनुपपत्तेः। ब्रह्मैव सन्ब्रह्माप्येति इति हि तत्र वक्तुं न्याय्यम्।
सर्वभेदनिरासेन सन्मात्रप्रतिपत्तिं वक्ष्यति। न च अदृष्टो मार्गो गमनायोपतिष्ठते स एनमविदितो न भुनक्ति इति श्रुत्यन्तरात्। एष देवपथः देवैरर्चिरादिभिर्गमयितृत्वेनाधिकृतैरुपलक्षितः पन्थः देवपथ उच्यते। ब्रह्म गन्तव्यं तेन च उपलक्षित इति ब्रह्मपथः। एतेन प्रतिपद्यमाना गच्छन्तो ब्रह्म इमं मानवं मनुसम्बन्धिनं मनोः सृष्टिलक्षणमावर्तं नावर्तन्ते आवर्तन्तेऽस्मिञ्जननमरणप्रबन्धचक्रारूढा घटीयन्त्रवत् पुनः पुनरित्यावर्तः तं न प्रतिपद्यन्ते नावर्तन्ते इति द्विरुक्तिः सफलाया विद्यायाः परिसमाप्तिप्रदर्शनार्था। इति 15खण्डभाष्यम्। 16 खण्डः रहस्यप्रकरणे प्रसङ्गात् आरण्यकत्वसामान्याच्च यज्ञे क्षत उत्पन्ने व्याहृतयः प्रायश्चित्तार्था विधातव्याः। तदभिज्ञस्य च ऋत्विजो ब्रह्मणो मौनमित्यत इदमारभ्यते। एष ह वै यज्ञो योऽयं पवत एष ह यन्निदं सर्वं पुनाति यदेष यन्निदं सर्वं पुनाति तस्मादेष एव यज्ञस्तस्य मनश्च वाक्च वर्तनी। एष वै एष वायुः योऽयं पवते अयं यज्ञः। ह वै इति प्रसिद्धार्थावद्योतकौ निपातौ। वायुप्रतिष्ठो हि यज्ञः प्रसिद्धः श्रुतिषु। स्वाहरा वातेधाः अयं वै यज्ञो योऽयं पवते इत्यादिश्रुतिभ्यः। वात एव हि चलनात्मकत्वात् क्रियासमवायी। वात एव यज्ञस्यारम्भको वातः प्रतिष्ठा इति च श्रवणात्। एष ह यन् गच्छन् चलन् इदं सर्वं जगत् पुनाति पावयति शोधयति। न हि अचलतः शुद्धिरस्ति। दोषनिरसनं चलतो हि दृष्टं न स्थिरस्य। यत् यस्माच्च यन् एष इदं सर्वं पुनाति। तस्मादेष एव यज्ञः यत्पुनातीति। तस्यैवं विशिष्टस्य यज्ञस्य वाक्च मन्त्रोच्चारणे व्यापृता। मनश्च यथाभूतार्थज्ञाने व्यापृतं। ते एते वाङ्मनसे वर्तनी मार्गौ। याभ्यां यज्ञस्तायमानः प्रवर्तते ते वर्तनी। प्राणापानपरिचलनवत्या हि वाचश्चित्तस्य चोत्तरोत्तरक्रमो यद्यज्ञः इति हि श्रुत्यन्तरम्। अतो वाङ्मनसाभ्यां यज्ञो वर्तत इति वाङ्मनसे वर्तनी उच्येते यज्ञस्य। तयोरन्यतरां मनसा संस्करोति ब्रह्मा वाचा होताध्वर्युरुद्गातान्यतरां सा यत्रोपाकृते प्रातरनुवाके पुरा परिधानीयाया ब्रह्मा व्यवदति। अन्यतरामेव वर्तनी संस्करोति हीयतेऽन्यतरा सा यथैकपाद्व्रजन्रथो वैकेन चक्रेण वर्तमानो रिष्यत्येवमस्य यज्ञो रिष्यति यज्ञं रिष्यन्तं यजमानोऽनुरिष्यति स इष्ट्वा पापीयान् भवति। तयोः वर्तन्योः अन्यतरां वर्तनीं मनसा विवेकज्ञानवता संस्करोति ब्रह्मा ऋत्विक्।
वाचा वर्तन्या होताध्वर्युरुद्गाता इत्येते त्रयोऽपि ऋत्विजः अन्यतरां वाग्लक्षणां वर्तनीं वाचैव संस्कुर्वन्ति। तत्रैवं सति वाङ्मनसे वर्तनी संस्कार्ये यज्ञे। अथ स ब्रह्मा यत्र यस्मिन् काले उपाकृते प्रारब्ध्ये प्रातरनुवाके शस्त्रे पुरा पूर्वं परिधानीयाया रुचः ब्रह्मा एतस्मिन्नन्तरे काले व्यवदति मौनं परित्यजति यदि तदा अन्यतरामेव वाग्वर्तनीं संस्करोति। ब्रह्मणा संस्क्रियमाणा मनोवर्तनी हीयते विनश्यति छिद्रीभवति अन्यतरा। स यज्ञः वाग्वर्तन्यैव अन्यतरया वर्तितुमशक्नुवन् ऋष्यति। कथमिवेति? आह स यथैकपात् पुरुषः व्रजन् गच्छन्नध्वानं ऋष्यति। रथो वैकेन चक्रेण वर्तमानो गच्छन् ऋष्यति। एवमस्य यजमानस्य कुब्रह्मणा यज्ञो ऋष्यति विनश्यति। यज्ञं ऋष्यन्तं यजमानोऽनुऋष्यति। यज्ञप्राणो हि यजमानः। अतो युक्तो यज्ञरेषेरेषस्तस्य। सः तं यज्ञमिष्ट्वा तादृशं पापीयान् पापतरो भवति। अथ यत्रोपाकृते प्रातरनुवाके न पुरा परिधानीयाया ब्रह्मा व्यवदत्युभे एव वर्तनी संस्कुर्वन्ति न हीयतेऽन्यतरा। स यथोभयपाद्व्रजन् रथो वोभाभ्यां चक्राभ्यां वर्तमानः प्रतितिष्ठत्येवमस्य यज्ञः प्रतितिष्ठति। यज्ञं प्रतितिष्ठन्तं यजमानोऽनुप्रतितिष्ठति। स इष्ट्वा श्रेयान् भवति। अथ पुनः यत्र ब्रह्मा विद्वान् मौनं परिगृह्य वाग्विसर्गमकुर्वन् वर्तते यावत् परिधानीयाया न व्यवदति। तथैव सर्वर्त्विजः उभे एव वर्तनी संस्कुर्वन्ति न हीयतेऽन्यतरापि। किमिवेत्याह पूर्वोक्तविपरीतौ दृष्टान्तौ। एवमस्य यजमानस्य यज्ञः स्ववर्तनीभ्यां वर्तमानः प्रतितिष्ठति स्वेन आत्मना विनश्यन्वर्तत इत्यर्थः। यज्ञं प्रतितिष्ठन्तं यजमानोऽनुप्रतितिष्ठति। सः यजमानः एवं मौनविज्ञानवद्ब्रह्मोपेतं यज्ञमिष्ट्वा श्रेयान् भवति श्रेष्ठो भवतीत्यर्थः। इति षोडशखण्डभाष्यम्। सप्तदशः खण्डः। अत्र ब्रह्मणो मौनं विहितम्। तद्रेषे ब्रह्मत्वकर्मणि च अथान्यस्मिंश्च हौत्रादिकर्मरेषे व्याहृतिहोमः प्रायश्चित्तमिति तदर्थं व्याहृतयो विधातव्या इत्याह। प्रजापतिर्लोकानभ्यतपत्तेषां तप्यमानानां रसां प्रावृहदग्निं पृथिव्या वायुमन्तरिक्षादादित्यं दिवः। प्रजापतिः लोकानभ्यतपत् लोकानुद्दिश्य तत्र सारजिघृक्षया ध्यानलक्षणं तपश्चचारा। तेषां तप्यमानानां लोकानां रसान् साररूपां प्रावृहत् उद्धृतवान् जग्राहेत्यर्थः। कान्? अग्निं रसं पृथिव्याः वायुमन्तरिक्षात् आदित्यं दिवः। स एतास्तिस्रो देवता अभ्यतपत्तासां तप्यमानाना रसां प्रावृहदग्नेरुचो वायोर्यजूंषि सामान्यादित्यात्।
पुनरप्येवमेवाज्ञाद्याः स एतास्तिस्रो देवता उद्दिश्य अभ्यतपत्। ततोऽपि सारं रसं त्रयीविद्यां जग्राह। स एतां त्रयीं विद्यामभ्यतपत्तसास्त्यमानाया रसां प्रावृहद्भूरित्यऋग्भ्यो भुवरिति यजुर्भ्यः स्वरिति सामभ्यः। तद्यदृक्तो ऋष्येद्भुः स्वाहेति गार्हपत्ये जुहुयादृचामेव तद्रसेनर्चां वीर्येणर्चां यज्ञस्य विरिष्टं सन्दधाति। स एतां पुनरभ्यतपत् त्रयीं विद्यां। तस्यास्त्यमानाया रसं भूरिति व्याहृतिं ऋग्भ्यो जग्राह। भुवरिति व्याहृतिं यजुर्भ्यः। स्वरिति व्याहृतिं सामभ्यः। अत एव लोकदेववेदरस महाव्याहृतयः। अतः तत्तत्र यज्ञे यदि ऋक्तः ऋक्सम्बन्धादृनिमित्तं ऋष्येत् यज्ञः क्षतं प्राप्नुयात्। भूः स्वाहेति गार्हपत्ये जुहुयात्। स तत्र प्रायश्चित्तिः। कथं? ऋचामेव। तदिति क्रियाविशेषणम्। रसेन ऋचां वीर्येण ओजसा ऋचां यज्ञस्य ऋक्सम्बन्धिनो यज्ञस्य विरिष्टं विच्छिन्नं क्षतरूपमुत्पन्नं सन्दधाति प्रतिसन्धत्ते। स यदि यजुष्टो ऋष्येद्भुवः स्वाहेति दक्षिणाग्नौ जुहुयाद्यजुषामेव तद्रसेन यजुषां वीर्येण यजुषां यज्ञस्य विरिष्टं सन्दधाति। अथ यदि सामतो ऋष्येत् स्वः स्वाहेत्याहवनीये जुहुयात् साम्नामेव तद्रसेन साम्नां वीर्येण साम्नां यज्ञस्य विरिष्टं सन्दधाति। अथ यदि यजुष्टो यजुर्निमित्तं ऋष्येत् भुवः स्वाहेति दक्षिणाग्नौ जुहुयात्। तथा सामनिमित्ते रेषे स्वः स्वाहेत्याहवनीये जुहुयात्। तथा पूर्ववद्यज्ञं सन्दधाति। ब्रह्मनिमित्ते तु रेषे त्रिष्वग्निषु तिसृभिर्व्याहृतिभिर्जुहुयात्। त्रय्या हि विद्यायाः स रेषः। अथ केन ब्रह्मत्वमित्यनयैव त्रय्या विद्यया इति श्रुतेः। न्यायान्तरं वा मृग्यं ब्रह्मत्वनिमित्ते रेषे। तद्यथा लवणेन सुवर्णं सन्दध्यात् सुवर्णेन रजतं रजतेन त्रपु त्रपुणा सीसं सीसेन लोहं लोहेन दारु दारुचर्मणा। एवमेषां लोकानामासां देवतानामस्यास्त्रय्या विद्याया वीर्येण यज्ञस्य विरिष्टं सन्दधाति। भेषजकृतो हा वा एष यज्ञो यत्रैवंविद्ब्रह्मा भवति। तद्यथा लवणेन सुवर्णं सन्दध्यात्। क्षारेण टङ्कणादिना खरे मृदुत्वकरं हि तत्। सुवर्णेन रजतमशक्यसन्धानं सन्दध्यात्। रजतेन तथा त्रपु। त्रपुणा सीसं। सीसेन लोहं। लोहेन दारु। दारु चर्मणा चर्मबन्धनेन। एवमेषां लोकानामासां देवतानामस्यास्त्रय्या विद्याया वीर्येण रसाख्येनौजसा यज्ञस्य विरिष्टं सन्दधाति। भेषजकृतो हा वा एष यज्ञः रोगार्ता इव पुमांश्चिकित्सकेन सुशिक्षितेन एष यज्ञो भवति।
कोऽसौ यत्र यस्मिन् यज्ञे एवंवित् यथोक्तव्याहृतिहोमप्रायश्चित्तवित् ब्रह्मा ऋत्विग्भवति स यज्ञ इत्यर्थः। एष ह वा उदकप्रवणो यज्ञो यत्रैवंविद्ब्रह्मा भवत्येवंविदं ह वा एषा ब्रह्माणमनुगाथा यतो यत आवर्तते तत्तद्गच्छति। किञ्च एष ह वा उदकप्रवण उद्निम्नो दक्षिणोच्छ्रायो यज्ञो भवति। उत्तरमार्गप्रतिपत्तिहेतुरित्यर्थः। यत्रैवंविद्ब्रह्मा भवति एवंविदं ह वै ब्रह्माणं ऋत्विजं प्रति एषा अनुगाथा ब्रह्मणः स्तुतिपरा यतो यत आवर्तते कर्मप्रदेशात् ऋत्विजां यज्ञः क्षतिभवन्। तत्तद्यज्ञस्य क्षतरूपं प्रतिसन्दधत् प्रायश्चित्तेन गच्छति परिपालयतीत्येतत्। मानवो ब्रह्मैवैक ऋत्विक्कुरूनश्वाभिरक्षत्येवंविद्ध वै ब्रह्मा यज्ञं यजमानं सर्वांश्चर्त्विजोभिरक्षति तस्मादेवंविदमेव ब्रह्माणं कुर्वीत नानेवंविदं नानेवंविदम्। मानवो ब्रह्मा मौनाचरणान्मननाद्वा ज्ञानवत्त्वात्। ततो ब्रह्मैवैकः ऋत्विक्कुरून् कर्तून् योद्धूनारूढानश्वा बडबा यथा अभिरक्षति। एवंवित् ह वै ब्रह्मा यज्ञं यजमानं सर्वांश्च ऋत्विजोभिरक्षति तत्कृतदोषापनयनात्। यत एवं विशिष्टो ब्रह्मा विद्वान् तस्मादेवंविदमेव यथोक्तव्याहृत्यादिविदं ब्रह्माणं कुर्वीत नानेवंविदं कदाचनेति। द्विरभ्यासोऽध्यायपरिसमाप्त्यर्थः। इति 17खण्डभाष्यम्। इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ छान्दोग्योपनिषद्भाष्ये चतुर्थोऽध्यायः समाप्तः।